नमस्सर्वेभ्यः संस्कृतलोकाय स्वागतम्। अद्यतनवीक्षणे चरवाणी विषये वयम् अवगच्छामः। अद्यत्वे चरवाणीहीनः कोऽपि न भवति। सर्वे सर्वदा चरवाणीं पश्यन्तः भवन्ति। निद्रासमये चरवाणीं दृष्ट्वा विलम्बेन निद्रां कुर्वन्ति, तदपि पार्श्वे चरवाणीं संस्थाप्य निद्रां कुर्वन्ति। यदि वयं चरवाण्यां *##0*7# इति योजयित्वा डैल् कुर्मः चेत् तस्य रेडियेशन् कियदस्ति इत्यपि तत्र दृश्यते, सम्यक् दृश्यते। तर्हि वयं *#0*7# इति डैल् कुर्मः चेत् तत्र अस्माकं कृते स्पष्टं ज्ञायते। तत्र 1.2 किलोवाट्स् आगच्छति। तदा आगच्छति चेत् वयं किं कर्तुं शक्नुमः? तद् दूरवाणीं पार्श्वे स्थापयितुं शक्नुमः। इतोपि 1.6 आगच्छति चेत् इतोपि दूरे स्थापनीयं, तस्मिन् प्रकोष्ठे एव न स्थापनीयम्। अतः अत्यन्तप्रमादकरं भवति। अतः सर्वेपि अवगच्छन्तु, दूरवाणीं निद्रासमये पार्श्वे न स्थापयेम, दूरे स्थापयित्वा एव निद्रां कुर्मः इति मुख्यविषयः।